ओम मन्त्रं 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 विष्णुवाप्रवचनं शिरेः मन्त्रशिरमन्त्रणः ओम पुष्पशिक्षामन्त्रणः महामुद्रां नमः शिवाय जगज्जनाय प्रभु वक्रकर्मदायको ओम नमः शिवाय तल्लजनाथाय हेतुविनय महे नारायण प्रिय दयामय शक्तिनाथ विशेषर विशेष विसंवरे आसनं शोधं प्रसादं प्रकितं पठित सजात बोध्यामि सजाता यवि नमः नमः भवे भवे नातिवर्षं भवे भवाय नमः भवे भवे नातिवर्षं भवे भवे नमः कामदेवाय नमः नमः दष्टाय नमः नमः शिष्टाय नमः रुद्राय नमः कलाय नमः बलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदाय नमः श्रोत्रमननाय नमः ओंकारभ्य तकारभ्य घोरघरत्रयंसरसेभ्य नमस्ते ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रं प्रचोदयात् ईशानं सर्वं श्रोतानं ब्रह्माधिपति ब्रह्माधिपति ब्रह्मं शिवसंसारसुरतमन्त्र श्री बलिङ्गेश्वरदेवाय रजोस्नानं भूषणं प्रभु अक्रमनायक भवाय पश्चिमी श्री बलिङ्गेश्वरदेवाय ब्रह्मं नमस्कारं महाप्रभु श्री श्रीदेवानंदिनी प्रभु अक्रमनायक प्रभु ओम शुक्लवत्र मंगलाकरण विद्यं प्रभु इष्टसमनंगरं दुःखकरण वेद निवारण महाप्रभु गौतम चंद्र प्रभु अक्रमनायक विजय मंगलकराथ महाप्रभु समस्त नमः शिवाय जगज्जनाय हे प्रभु अक्रमनायक प्रभु नायक संतन महाप्रभु सकल वेद महाप्रभु प्रभु सभापराधि प्रभु मंगल।